मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायनये प्रवेशं युक्तेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। पूर्वतनकक्षायां वयं प्रमेयाणां विषये पश्यन्तः आस्म। तत्र कथम् एकैकं प्रमेयं स्वीक्रियते इति विषये आत्मनः विषये व्याख्यानं कृतम् अस्ति। पूर्वम् एतदुक्तमासीत्, आत्मशरीरेन्द्रिय अर्थबुद्धिमनः प्रवृत्तिदोष प्रेत्यभाव फलदुःखापवर्गास्तु प्रमेयम् इति इत्यत्र आत्मा इति विषयः स्वीकृतः। आत्मनः साधनं कृतं नैयायिकैः अनुमानप्रमाणद्वारा। आत्मा नित्यः विभुः अनेकः इत्यादिकं सर्वम् उक्तम्। तदनन्तरं शरीरम् इति विषयः स्वीकृतः। शरीरम् इत्यत्रापि शरीरस्य किं लक्षणम् इति उक्तम्। तदनन्तरम् एकैकशः इन्द्रियम् इति विषये इन्द्रियस्य लक्षणम् उक्त्वा इन्द्रियाणि कतिविधानि कानि तानि इति एकैकस्य इन्द्रियस्य विषये व्याख्यानं प्रचलति स्म ह्यः। तानि च इन्द्रियाणि षट्: घ्राण रसन चक्षुः त्वक् श्रोत्र मनांसि इति। तत्र गन्धोपलब्धिसाधनम् इन्द्रियं घ्राणं नासाग्रवर्ति। तच्च पार्थिवं गन्धवत्वात् घटवत्। गन्धवत्वं च गन्धग्राहकत्वात्। यदिन्द्रियं रूपादिषु पञ्चसु मध्ये यं गुणं गृह्णाति तदिन्द्रियं तद्गुणसंयुक्तं यथा चक्षुरूपग्राहकं रूपवत् इति एतावत्पर्यन्तम् अस्माभिः पठितमस्ति। तदनन्तरं रसनेन्द्रियविषये सः वदति। रसोपलब्धिसाधनम् इन्द्रियं रसनं जिह्वाग्रवर्ति। तच्च आप्यं रसवत्वात्। रसवत्वं च रूपादिषु मध्ये रसस्यैव अभिव्यञ्जकत्वात् लालावत् इति सः कथयति। रसोपलब्धिसाधनं, रसस्य यदुपलब्धिसाधनं वयं जानीमः। षड् रसाः सन्ति। आयुर्वेदे तु अत्यन्तं प्रसिद्धमस्ति। मधुर आम्ल लवण कटु कषाय तिक्त भेदात् षड् रसाः प्रसिद्धाः सन्ति। तादृशानां षड् रसानाम् उपलब्धिसाधनं प्राप्तिसाधनं यदिन्द्रियमस्ति रसनेन्द्रियं, तत् कुत्र अस्ति? रसनेन्द्रियं जिह्वाग्रवर्ति, जिह्वायाः अग्रभागे अस्ति। वयं सर्वे किं चिन्तयामः? वयं दर्शनं वा अथवा अनुभवः वा इदानीं रसनेन्द्रियम् इत्युक्तं वयं सर्वे जिह्वया जानीमः इति सामान्यतः उच्यते। अत्र नैयायिकाः वदन्ति जिह्वया इति नास्ति, जिह्वायां रसनेन्द्रियम् इति अस्ति। तच्च रसनेन्द्रियं जिह्वाग्रवर्ति, जिह्वायाः अग्रभागे भवति। तद् अतीन्द्रियम् इति तेषां मतं। सर्वत्रापि तथैव। घ्राणम् अत्र पूर्वम् उक्तं, घ्राणं नासाग्रवर्ति इति। घ्राणेन्द्रियमिति किञ्चन अस्ति, तद् नासिकायाः अग्रभागे अस्ति इति तेषां मतम्। अतीन्द्रियमिति। सर्वाणि इन्द्रियाणि अतीन्द्रियाण्येव। तच्च आप्यं रसवत्वात्। एतद् यत् रसनेन्द्रियमस्ति आप्यं जलीयम् इति नैयायिकानां मतम्। रसवत्वात्, रसः अस्ति इत्यतः तद् जलीयम्। तर्हि रसवत्वं कीदृशं? तत् सः वदति। रसवत्वं च रूपादिषु मध्ये रसस्यैव अभिव्यञ्जकत्वात् लालावत्। यथा पूर्वम् उक्तं तथा अत्रापि सः वदति। रसवत्वं कीदृशम् इत्युक्ते रूपादिषु मध्ये रूपरस इत्यादिषु गुणेषु रसस्यैव अभिव्यञ्जकत्वात्। रसमेव सः अभिव्यञ्जयति लालावत्।
यथा लालारसः अस्ति, मुखे विद्यमानः लालारसः अस्ति, सः रसमेव अभिव्यञ्जयति, तद्वत् रसवत्वमपि तादृशमेव। रूपादिषु नैकेषु गुणेषु रसस्यैव अभिव्यञ्जकत्वात् इति रसनेन्द्रियविषये वदति। तदनन्तरं चक्षुरिन्द्रियविषये वदति। रूपोपलब्धिसाधनम् इन्द्रियं चक्षुः कृष्णताराग्रवर्ति, तच्च तैजसं रूपवत्वात्। रूपादिषु पञ्चसु मध्ये रूपस्यैव अभिव्यञ्जकत्वात् प्रदीपवत्। चक्षुरिन्द्रियं कुत्र अस्ति, किं तत् इति प्रश्ने सति सः वदति, रूपोपलब्धिसाधनं, रूपं यदस्ति, घटादीनां वा पटादीनां वा यद् रूपमस्ति, वर्णः इति यद् वदामः, रूप उपलब्धिसाधनं कीदृशं तत् इन्द्रियं चक्षुः इत्युच्यते। चक्षुरिन्द्रियं कुत्र अस्ति, कृष्णताराग्रवर्ति। अस्माकं नेत्रयोः यः कृष्णवर्णीयभागः अस्ति, कृष्णवर्णीयभागस्य मध्यभागे अस्ति इति नैयायिकाः वदन्ति। कृष्णतारा अग्रवर्ति, कृष्णवर्णीयभागस्य अग्रभागे एतत् चक्षुरिन्द्रियमस्ति। तत्र प्रश्नः भवितुमर्हति, अन्धाः ये सन्ति तेषामपि नेत्रं भवति, किन्तु ते द्रष्टुं न शक्नुवन्ति। तत्र एते नैयायिकाः वदन्ति, तेषां तत् चक्षुरिन्द्रियं नास्ति, नाम कृष्णताराग्रवर्ति यत् इन्द्रियं भवितव्यं तद् नास्ति, अतः ते द्रष्टुं न शक्नुवन्ति। नेत्रं तु भवति तेषां, किन्तु कुत्र द्रष्टुं, कथं द्रष्टुं न शक्नुवन्ति इत्युक्ते चक्षुरिन्द्रियं तेषां नास्ति इत्यतः ते द्रष्टुं न शक्नुवन्ति। एतत् चक्षुरिन्द्रियं कीदृशं तत्, तैजसं, तेजस्सम्बन्धि एतत्। कथं तेजस्सम्बन्धि इति वदन्ति, रूपवत्वात्। रूपम् अस्ति इत्यतः तत् तैजसम् इति नैयायिकाः वदन्ति। कथं वदन्ति तैजसम् इति, रूपादिषु पञ्चसु मध्ये रूपस्यैव अभिव्यञ्जकत्वात् प्रदीपवत्। यथा दीपः, यदि वयं दीपं ज्वालयामः, दीपः कम् अभिव्यञ्जयति, रूपमेव अभिव्यञ्जयति, नाम वर्णं वा अथवा विद्यमानं पदार्थम् अभिव्यञ्जयति। तथैव एतत् चक्षुरिन्द्रियमपि रूपमेव अभिव्यञ्जयति। रूपादिषु पञ्चसु मध्ये रूपस्यैव अभिव्यञ्जकत्वात् प्रदीपवत्। अतः एतत् चक्षुरिन्द्रियं तैजसम् इति उच्यते। अस्तु, तर्हि त्वगिन्द्रियं कीदृशं, स्पर्शोपलब्धिसाधनम् इन्द्रियं तत् सर्वशरीरव्यापि, तत्तु वायवीयं, स्पर्शवच्च। रूपादिषु पञ्चसु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् अङ्गसङ्गिसलिलशैत्य अभिव्यञ्जक व्यजनपवनवत्। अत्र पवनः आगतः अस्ति, त्वगिन्द्रियस्य लक्षणं वदति। त्वगिन्द्रियं कीदृशं, स्पर्श उपलब्धिसाधनम् इन्द्रियं त्वक्। स्पर्शः येन इन्द्रियेण गृह्यते तदिन्द्रियं त्वगिन्द्रियम् इति उच्यते। वयं किमपि वस्तु स्पृशामः, तद् वस्तु, तस्य वस्तुनः विषये अस्माकं ज्ञानं कथं जायते, त्वगिन्द्रियद्वारा जायते। तदेव सः वदति, स्पर्श उपलब्धिसाधनम् इन्द्रियं त्वक्, सर्वशरीरव्यापि, समग्रे शरीरे त्वगिन्द्रियं व्याप्तमस्ति। तद् वयं जानीमः एव, प्रसिद्धं, चर्म सर्वत्र अस्ति, सर्वशरीरव्यापि। तत्तु वायवीयम्। एते नैयायिकाः वदन्ति, यत् त्वगिन्द्रियमस्ति तद् वायवीयं, वायुसम्बन्धि। कथं तत् वायवीयम् इति उच्यते, त्वगिन्द्रियम् इत्युक्ते अग्रे सः वदति कथमिति, स्पर्शवच्च, वायवीयं स्पर्शवच्च, स्पर्शयुक्तमपि। त्वगिन्द्रियं स्पर्शगुणयुक्तमपि। रूपादिषु पञ्चसु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात्।
रूपरसगन्धस्पर्श इत्यादिषु पञ्च स्वीकृतं शब्दः अपि स्वीकृतः। रूपरसगन्धस्पर्शशब्देषु स्पर्शस्यैव अभिव्यञ्जकत्वात् त्वगिन्द्रियेण स्पर्श एव गृह्यते, न तु अन्यत् किमपि। रूपं वा रसः वा गन्धः वा न गृह्यते, स्पर्श एव गृह्यते। अतः रूपादिषु पञ्चसु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् एतत् स्पर्श उपलब्धिसाधनम् इन्द्रियं त्वगिन्द्रियम् इति उच्यते। कथं तत्र उच्यते? तदा सः एकं दृष्टान्तं दर्शयति। अंगसंगी सलिल शैत्य अभिव्यंजक व्यजन पवनवत्। प्राचीन कालेपि एतादृशं तन्त्रज्ञानम् आसीत् इति अस्माभिः ज्ञायते। एषु दिनेषु एसी यन्त्रं प्रायः भवति, अथवा यदि कूलर् इति तादृशं यन्त्रं वयं यदि पश्यामः, तत्र तस्य यन्त्रस्य अन्तः शीतलं जलं स्थापितं भवति। शीतलं जलं पृष्ठतः भवति, तस्य पुरतः एकं व्यजनं स्थापितं भवति। व्यजनं वेगेन प्रवहति, तदा शीतलजलस्य सेचनं तत् करोति तद् यन्त्रं। यदा शीतलजलस्य सेचनं करोति व्यजनस्य कारणतः अस्माकं शैत्यबिन्दूनां स्पर्शः भवति। तदेव सः वदति, अंगसंगी सलिल शैत्य अभिव्यंजक व्यजन पवनवत्। व्यजनस्य यः वायुः अस्ति सः कीदृशः वायुः? अंगसंगी सलिल शैत्यम् अभिव्यञ्जयति। अंगसंगी शरीरस्य संगः, सहवासः अथवा संयोगः भवति कस्य? सलिल शैत्यस्य, जलशैत्यस्य अभिव्यञ्जकः भवति। कः अभिव्यञ्जकः भवति? व्यजन पवनः। व्यजने विद्यमानः वायुः यथा शरीरं प्रति शीतलजलस्य सेचनं करोति, अस्माकं शैत्यमिति स्थानं भवति। तस्य कारणं किमस्ति? स्पर्श त्वगिन्द्रियमेव तत्र कारणं भवति। अतः रूपादिषु पञ्चसु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् तच्च वायवीयमस्ति त्वगिन्द्रियं स्पर्शवच्च स्पर्शयुक्तं च इति नैयायिकानां मतम्। अग्रे श्रोत्रेन्द्रियं सः वदति, शब्दोपलब्धिसाधनम् इन्द्रियं श्रोत्रम्। शब्दोपलब्धिसाधनम् इन्द्रियं श्रोत्रम्। तच्च कर्णशुष्कुल्यवच्छिन्नम् आकाशमेव, न द्रव्यान्तरम् शब्दगुणकत्वात्। तदपि शब्दग्राहकत्वात्। यदिन्द्रियं रूपादिषु पञ्चसु मध्ये यद्गुणग्राहकं तद्गुणयुक्तं, यथा चक्षुरादि रूपादियुक्तं। शब्दग्राहकं च श्रोत्रम्, अतः शब्दगुणकम्। नैयायिकाः एवं वदन्ति, शब्दोपलब्धिसाधनं यदि इन्द्रियमस्ति तत् श्रोत्रेन्द्रियम् इति वदन्ति। शब्द उपलब्धि, शब्दः अस्माभिः कथं गृह्यते? कर्णाभ्यां गृह्यते, तदेव श्रोत्रेन्द्रियम्। श्रोत्रेन्द्रियं किम् इत्युक्ते सः इतोपि स्पष्टं वदति, तच्च कर्णशुष्कुल्यवच्छिन्नम् आकाशमेव। श्रोत्रेन्द्रियं किम् इत्युक्ते सः वदति, कर्णशुष्कुली, यः कर्णस्य बाह्यभागः अस्ति तस्य नाम कर्णशुष्कुली इति नैयायिकाः वदन्ति। कर्णशुष्कुली अवच्छिन्नं तत्सहितं यद् आकाशमस्ति, स्पेस् इति यदस्ति, तदेव श्रोत्रेन्द्रियम् इति नैयायिकानां मतम्। श्रोत्रेन्द्रियमिति कुत्रचित् अन्तः नास्ति, कर्णशुष्कुल्यवच्छिन्नम् आकाशमेव। कर्णशुष्कुली सम्बद्धं यद् आकाशमस्ति तदेव श्रोत्रेन्द्रियम्, न द्रव्यान्तरम्। अन्यत् किमपि द्रव्यम् इति एतत् न। शब्दगुणकत्वात्, शब्दगुणः तत्र अस्ति आकाशस्य शब्दगुणत्वात्। एतैः किम् अङ्गीकृतमस्ति नैयायिकैः? आकाशः यः अस्ति सः शब्दगुणकः, शब्दाश्रयः। अतः यदि अस्माभिः श्रोत्रेन्द्रियेण शब्दः गृह्यते इति वदामः, आकाशः कश्चन अस्ति इति तत्र अङ्गीकरणीयम्। कुत्र अस्ति आकाशः? कर्णशुष्कुल्यवच्छिन्नः आकाशः अस्ति, स एव तदेव श्रोत्रेन्द्रियम्।
किमर्थं तदपि शब्दग्राहकत्वात् शब्दग्राहकत्वं तस्य अस्ति अतः तद् श्रोत्रेन्द्रियं कथं निरूप्यते यदिन्द्रियं रूपादिषु पञ्चसु मध्ये यद्गुणग्राहकं तद् तद्गुणग्राहकम् इति सामान्यतः अनुमानं करोति यदिन्द्रियं यत्किमपि इन्द्रियं कीदृशं तद् रूपादिषु पञ्चसु मध्ये रूपरसगन्धस्पर्श शब्दानां मध्ये यद्गुणग्राहकं यं गुणं गृह्णाति तद् तद्गुणग्राहकम् इति पूर्वतनं वयं दृष्टवन्तः कथम् उदाहरणम् उच्यते यथा चक्षुरादि रूपग्राहकं रूपादियुक्तं चक्षुरिन्द्रियम् इति वयं स्वीकुर्मः यदिन्द्रियं चक्षुरिन्द्रियं रूपादिषु पञ्चसु मध्ये रूपरसगन्धस्पर्श शब्दानां मध्ये यद्गुणग्राहकं रूपग्राहकं चक्षुरिन्द्रियं तद् तद्गुणग्राहकं रूपग्राहकम् इति वक्तव्यं रूपादियुक्तं तथैव अत्रापि शब्दग्राहकं यदिन्द्रियं श्रोत्रेन्द्रियं रूपादिषु पञ्चसु मध्ये रूपरसगन्धस्पर्श शब्दानां मध्ये यद्गुणग्राहकं स्पर्शगुणग्राहकं तद् तद्गुणयुक्तं स्पर्शगुणयुक्तम् अत्र किं स्वीकरणीयम् अस्माभिः श्रोत्रेन्द्रियं यद्गुणग्राहकं शब्दगुणग्राहकं तद् तद्गुणयुक्तं शब्दगुणयुक्तं शब्दग्राहकं च श्रोत्रम् अतः शब्दगुणकम् अतएव तर्कसङ्ग्रहयुक्तं शब्दगुणकम् आकाशम् इति स्पष्टमेव अत्र मनसः इन्द्रियत्वं स्वीकृत्य लक्षणं वदति सुखाद्युपलब्धिसाधनम् इन्द्रियं मनः तच्च अणुपरिमाणं हृदयान्तर्वर्ति सुखादि उपलब्धिसाधनम् उपलब्धिः प्राप्तिः इत्यर्थः सुखादि उपलब्धिसाधनम् इन्द्रियं यदस्ति तद् मनः इत्युच्यते सुखं वा दुःखं वा इत्यादि प्राप्तिः येन इन्द्रियेण भवति तदिन्द्रियं मन इन्द्रियं तच्च अणुपरिमाणम् अस्ति अणुपरिमाणकम् कुत्र अस्ति मन इन्द्रियं हृदयान्तर्वर्ति हृदयस्य अन्तर्भागे अस्ति इति एतावत्पर्यन्तं सः इन्द्रियं निरूपितवान् इन्द्रियस्य लक्षणं किम् अस्ति शरीरसंयुक्तं ज्ञानकरणम् अतीन्द्रियम् इति इन्द्रियलक्षणम् इन्द्रियाणि कानि इति प्रश्नस्य उत्तरमासीत् घ्राणेन्द्रियं रसनेन्द्रियं चक्षुरेन्द्रियं त्वगिन्द्रियं श्रोत्रेन्द्रियं मनइन्द्रियं च एकैकस्य इन्द्रियस्यापि लक्षणम् अत्र एतावता प्रतिपादितम् इदानीं सः पृच्छति ननु चक्षुरादि इन्द्रियसद्भावे किं प्रमाणम् नैयायिकः अस्ति अतः पृच्छति इन्द्रियस्य किं प्रमाणम् चक्षुरिन्द्रियसद्भावे अथवा इन्द्रियसद्भावे किं प्रमाणम् इति प्रश्नः उच्यते अनुमानं करोति अत्र अनुमानमेव प्रमाणम् तथा हि रूपादि उपलब्धयः कारणसाध्याः क्रियात्वात् छिदिक्रियावत् इत्यनुमानम् इन्द्रियमस्ति इत्यत्र किं प्रमाणम् इति पृच्छति सः नैयायिकः तस्य उत्तरं वदति रूपादि उपलब्धयः रूपं रसः गन्धः स्पर्शः शब्दः इत्यादि उपलब्धयः याः सन्ति तेषां करणसाध्याः किमपि करणं स्यादेव तत्र नो चेत् कथं लभ्यते कथं तत्र रूपं वा रसः वा स्पर्शः वा गन्धः वा कथं ग्रहीतुं शक्यते क्रियात्वात् सा क्रिया अस्ति छिदिक्रिया यथा अस्माभिः वृक्षस्य छेदनं क्रियते छेदनं परशुना तस्य छेदनं क्रियते इत्यतः एव परशु दारुखण्डनं भवति तत्र छिदिक्रिया यथा करणसाध्या अस्ति दारुणः यदि अस्माभिः विभागः साधनीयः तदा तत्र काचित् क्रिया भवेत् छिदिक्रिया द्वारा एव अस्माभिः विभागः प्राप्यते अतः तद्वत् अत्रापि रूपं रसः गन्धः स्पर्शः इत्यादीनाम् उपलब्धिः अस्ति सा च उपलब्धिः करणसाध्या करणं किमपि स्यादेव किमर्थं क्रियात्वात् क्रिया तत्र अस्ति इत्यतः किम् उदाहरणं छिदिक्रियावत् इत्यनुमानेन इन्द्रियत्वं तेन साधितम् तदनन्तरम् अर्थः इति वदति यदि वयं तत्र पूर्वं स्मरामः
आत्म शरीर इंद्रिय अर्थ बुद्धि मन प्रवृत्ति दोष प्रत्यय भाव फल दुःख अपवर्गास्तु इति इत्यत्र आत्मा उक्तः शरीरम् उक्तम् इन्द्रियम् उक्तम् इदानीम् अर्थः इति अर्थविषये सः कथयति अर्थः नाम कः पुरतः विद्यमानः सर्वः अपि अर्थ एव पदार्थः इति वयं वदामः पदार्थः इत्यस्य अर्थः इत्यस्य तात्पर्यं किम् पदं किमपि पदं वदामः तस्य कः अर्थः इत्युक्ते तत् वस्तु एव तस्य अर्थः इदानीं पुस्तकम् इति यत् वदामः यदि वदामः पुस्तकं नाम पुरतः यद् दृश्यते तत् पुटादि संयुक्तं यत् भवति तत् पुस्तकम् इति शब्दः शब्दस्य कः अर्थः इत्युक्ते पूर्ववर्ती यः पदार्थः स एव अर्थः पदार्थः इत्येव अर्थः षट् पदार्थाः अर्थाः नाम के षट् पदार्थाः के ते पदार्थाः द्रव्य गुण कर्म सामान्य विशेष समवायाः अत्र एतस्य मते षडेव पदार्थाः प्रमाणादयः यद्यपि अत्रैव अन्तर्भवन्ति तथापि प्रयोजनवशात् भेदेन क्रियते अत्र सः वदति प्रमाणमिति इत्यादि विषयाः अपि अत्रैव अन्तर्भवन्ति तथापि प्रयोजनवशात् भेदेन क्रियते प्रमाणानि इति यानि उक्तानि तानि अत्रैव अन्तर्भावयितुं शक्यानि द्रव्यगुणकर्म इत्यादिषु किन्तु पृथक् किमर्थम् उक्तं तेषां प्रयोजनवशात् प्रमाणविषये अस्माभिः सम्यक् ज्ञातव्यमस्ति अतः भेदेन कीर्तनं पूर्वमेव अस्माभिः प्रमाणानि कानि इत्यादि पृथक् एव अस्माभिः तस्य विषये व्याख्यानं कृतमस्ति प्रमाणादयः यद्यपि अत्रैव अन्तर्भवन्ति तथापि प्रयोजनवशात् प्रयोजनमस्ति इत्यतः भेदेन कीर्तनं पृथक् अस्माभिः व्याख्यातमस्ति अत्र न्यायभाष्ये काचित् पङ्क्तिरस्ति अस्माकम् अत्र विषयस्य प्रतिपादनदृष्ट्या तत्र वदति सः तत्र संशयादीनां पृथक्वचनम् अनर्थकम् यदि वयं प्रथमं सूत्रं स्मरामः प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त इति दीर्घं सूत्रम् उक्तं तत्र सः वदति इदानीं भाष्ये एवमस्ति कस्मिन् भाष्ये न्यायभाष्ये वात्स्यायनः एतां पङ्क्तिं लिखति तत्र संशयादीनां पृथक्वचनम् अनर्थकम् संशय प्रयोजन इति सर्वम् अस्ति खलु तत् पृथक् वचनं पृथक् कथनमेव अनर्थकम् किमर्थम् संशयादयः यथा सम्भवं प्रमाणेषु प्रमेयेषु च अन्तर्भवन्तः न व्यतिरिच्यन्ते संशय प्रयोजन दृष्टान्त सिद्धान्त इति सर्वं यदुक्तं प्रमाण प्रमेय इति उभयत्रैव अन्तर्भावयितुं शक्यते प्रमाणेषु प्रमेयेषु च अन्तर्भवन्तः न व्यतिरिच्यन्ते ते पृथक् न सन्ति वस्तुतः अतः संशयादीनां पृथक्वचनम् अनर्थकम् इति वदति तत्र सः समाधानं कथयति सत्यमेव एतत् भवता उक्तं सत्यम् इमास्तु चतस्रो विद्याः चतस्रः विद्याः इति प्रसिद्धाः काः सन्ति त्रयी वार्ता दण्डनीतिः अन्वीक्षिः इति चतस्रः विद्याः प्रसिद्धाः वयं जानीमः इमास्तु चतस्रः विद्याः पृथक् स्थानाः पृथक् प्रस्थानानि इति वदामः प्राणभृताम् अनुग्रहाय उपदिश्यन्ते मनुष्याणाम् अनुग्रहाय उपदिष्टाः सन्ति तेषु चतुर्षु त्रयी वार्ता दण्डनीति अन्वीक्षिकी इत्यत्र चतुर्थी इयम् अन्वीक्षिकी न्यायविद्या अन्वीक्षिकी इत्यस्य अर्थः कः न्यायविद्या इत्यर्थः एषा चतुर्थी अस्ति चतुर्थस्थाने अस्ति एषा न्यायविद्या अस्माभिः अधीयमाना अस्ति तस्याः पृथक् प्रस्थानाः तस्यां न्यायविद्यायां पृथक् प्रस्थानाः संशयादयः पदार्थाः सन्ति पृथक् यद्यपि पृथक् वक्तव्यं नास्ति प्रमाणप्रमेय इत्यत्र अन्तर्भावयितुं शक्यते किमर्थं तर्हि पृथक् उक्तं तेषां पृथक् वचनम् अन्तरेण अध्यात्मविद्यामात्रम् इयं स्यात् तेषां पृथक् वचनम् अन्तरेण अध्यात्मविद्यामात्रम् इयं स्यात् यदि तेषां पृथक् वचनं न स्यात् तर्हि अध्यात्मविद्यामात्रम् इयं स्यात् अध्यात्मविद्या यथा अस्ति तथैव एतदपि स्यात् यथा उपनिषदः
किमर्थमस्ति तत्र मूलमेव अस्ति खलु पृथक् पृथक् किमर्थम् उपनिषदः इत्युक्ते तत्र उच्यते पृथक् वचनं पृथक् किमर्थमुक्तम् इत्युक्ते प्राणभृताम् अनुग्रहाय मनुष्याणाम् अनुग्रहाय एव यथा उपनिषदः व्याख्याताः सन्ति वेदान्ते तथा अत्रापि संशयादयः पृथक् व्याख्याताः तस्मात् संशयादिभिः पदार्थैः पृथक् प्रस्थाप्यन्ते पृथक् अत्र संशय प्रयोजन दृष्टान्त सिद्धान्त इति पृथक् वचनं क्रियते अग्रे तस्य व्याख्यानमपि करिष्यते अत्र वदति सः द्रव्यं नाम किम् इति यत् पूर्वोक्तेन उक्तम् अर्थः नाम कः इति यदा प्रश्नः स्वीकृतः अर्थः षट् पदार्थाः द्रव्य गुण कर्म सामान्य विशेष समवायः षट् पदार्थाः एकैकस्य पदार्थस्य विषये इदानीं कथयति द्रव्यम् इति प्रथमः पदार्थः द्रव्यं तत्र समवायिकारणं द्रव्यम् एतदेव आरम्भे व्याख्यातमासीत् द्रव्यं द्रव्यम् इति लक्षणम् इदानीं वदति एतावत् कालानन्तरं समवायिकारणं द्रव्यम् समवायिकारणं द्रव्यम् यस्य कस्यापि पदार्थस्य समवायिकारणम् इति यत् भवति तद् द्रव्यमेव गुणाश्रयो वा अथवा गुणाश्रयः द्रव्यम् इति वक्तुं शक्यते गुणाः नाम के रूपरसगन्धस्पर्श इति चतुर्विंशतिः गुणाः सन्ति तेषां गुणानाम् आश्रयः कः भवति द्रव्यमेव भवति द्रव्यं यद्यद् भवति तत्सर्वं कस्यापि समवायिकारणं भवत्येव नाम द्रव्यस्य किमपि समवायिकारणं यत् किमपि समवायिकारणं यद् भवति तत्सर्वं द्रव्यमेव भवति इति अस्माभिः ज्ञातव्यम् तानि द्रव्याणि कानि पृथिव्यप् तेजो वायुवाकाश कालदिगात्ममनांसि नमैव तानि द्रव्याणि पृथिवी अप् तेजः वायुः आकाशः कालः दिक् आत्मा मनः इति एतानि नवद्रव्याणि तत्र एकैकस्य द्रव्यस्य विषये इदानीं व्याख्यानं करोति नवद्रव्याणि सन्ति प्रसिद्धानि न्यायशास्त्रे पृथिवी अप् तेजः वायुः आकाशः कालः दिक् आत्मा मनः अप् इत्यस्य जलं त्यक्तः पृथिवी अन्यत् सर्वं प्रसिद्धमस्ति तेजः वायुः आकाशः कालः इति अत्र एकैकस्यापि वैशिष्ट्यमस्ति एतद् अग्रे अग्रे सः स्पष्टीकरोति वयं सामान्यतः पृथिवी इत्यस्य भूमिः इत्यर्थं चिन्तयामः अत्र पृथिवी इत्यस्य भूमिः इत्यर्थः नास्ति यद्यद् यः यः पदार्थः अस्ति दृश्यमानः घनपदार्थः सामान्यतः पृथिवी इति वक्तुं शक्यते अत्र आङ्ग्लभाषया अर्थ इति दत्तमस्ति तत्र अर्थ इति अर्थः सङ्गतः न भवति अत्र पृथिवीत्वसामान्यमिति पृथ्वी आदौ पङ्क्तिं पठामि पृथिवी तत्र पृथिवीत्वसामान्यवती पृथ्वी काठिन्य कोमलत्वादि अवयवसंयोग विशेषेण युक्ता घ्राण शरीर मृत्पिंड पाषाण वृक्षादि रूप रस गंध स्पर्श संख्या संयोग विभाग परत्व अपरत्व द्रवत्व संस्कारवती सा च द्विविधा नित्या अनित्या च नित्या परमाणु रूपा अनित्या कार्य रूपा द्विविधायाः अपि रूप रस गंध स्पर्शाः अनित्याः पाकजाश्च पाकः तेजस्संयोगः तेन पृथिव्याः पूर्वरूपादयः नश्यन्ति अन्ये जन्यन्ते इति पाकजाः अत्र सः वदति पृथिवीत्वसामान्यवती पृथिवी पृथिवीत्वं यत्र अस्ति सामान्यमित्यस्य जातिः इत्यर्थः पृथिवीत्वजातिः यत्र अस्ति सा पृथिवी सामान्यवती सामान्ययुक्ता इत्यर्थः सा पृथिवी पुनः कीदृश गुणयुक्ता काठिन्य कोमलत्वादि अवयव संयोग विशेषेण युक्ता अस्माकं शरीरमपि पञ्चभूतात्मकम् इति वयं वदामः
अस्माकं शरीरेपि पञ्चभूतानि सन्ति भिन्नभिन्न प्रमाणयुक्तानि। अतः मनुष्याणां सामान्यतः एवं अन्य प्रादेशिकभाषासुपि यदा कोऽपि मनुष्यः दिवङ्गतः मृतः भवति तदा तस्य विषये उच्यते, तस्य पार्थिवशरीरस्य अन्त्यसंस्कारः इति उच्यते। तस्य किं तात्पर्यम्? अस्माकं यत् शरीरमस्ति पञ्चभूतात्मकं शरीरं, पञ्चभूतेषु अपि मुख्यं द्रव्यं किं तत्र? पृथिवी एव मुख्यं तत्र। अतः पार्थिवं शरीरम् इति सामान्यतः व्यवहारः। तस्य अर्थः कः? पृथिवी सम्बद्धम् इति अर्थः। पृथिवी अंशः अस्माकं शरीरे अधिकः अस्ति, अतः शरीरं पार्थिवम् इति व्यवहारः। तस्मिन् तादृशे शरीरे काठिन्यकोमलत्वादि अवयवसंयोगविशेषाः भवन्ति। अस्माकं शरीरे केवलम् अस्माकम् इत्येव न, शरीरे सर्वत्रापि काठिन्यं भवति, कोमलत्वं भवति, अवयवसंयोगविशेषाः ते सर्वे। एकमङ्गं कोमलं भवति, एकमङ्गं कठिनं भवति इति एते सर्वे पृथिव्याः गुणाः। अस्तु, तर्हि एषा पृथिवी कुत्र कुत्र अस्ति, कीदृशी अस्ति इत्युक्ते घ्राणशरीरमृत्पिण्डपाषाणवृक्षादिरूपा। पृथिवी इति पृथिवीत्वं कुत्र कुत्र अस्ति? घ्राणे अस्ति, घ्राणेन्द्रिये अस्ति, शरीरम् अस्ति, पार्थिवं शरीरं पृथिवी सम्बद्धं, मृत्पिण्डः मृत्तिकायां पार्थिवम् इति वयं व्यवहरामः पृथिवी इति, पाषाणे पृथिवी इति व्यवहरामः, वृक्षेषु पृथिवी इति व्यवहरामः। एवं पृथिवी अत्यन्तं प्रसिद्धा एव। तत्र पृथिव्यां के गुणाः सन्ति इति कथयति। रूपं, रसः, गन्धः, स्पर्शः, संख्या, संयोगः, विभागः, परत्वम्, अपरत्वं, द्रवत्वं, संस्कारः, एते सर्वेपि पृथिव्यां गुणाः सन्ति। एतत्तु प्रसिद्धम् एव, सामान्यतः सरलतया एव ज्ञायते। सा च द्विविधा। अत्र सर्वत्रापि वदति, पृथिव्यां तेजो वायु इति सर्वत्रापि एवमेव सः प्रतिपादयति। द्विविधा भवति एषा पृथिवी, द्विविधा, नित्या अनित्या च। नित्या अनित्या इति विभागः, नित्य अनित्य विभागः सर्वत्रापि कृतः अस्ति। पृथिव्यां तेजो वायु सर्वत्रापि नित्यत्वम् अनित्यत्वम् इति विभागः दृश्यते। कथं विभागः इत्युक्ते नित्या परमाणुरूपा। नित्यभागः कः अस्ति इत्युक्ते परमाणुरूपं यद् भवति, इदानीं पृथिवी परमाणु यः अस्ति सः नित्यः, तस्य नाशः नास्ति। अवशिष्टं किम्? अनित्या कार्यरूपा। अवशिष्टं यदस्ति कार्यरूपं दृश्यते बहिः, कार्यम् इति यद् दृश्यते तद् अनित्यम्। विविधपृथिव्याः अपि नित्यानित्यरूपपृथिव्याः अपि रूपरसगन्धस्पर्शाः नित्याः। यत् यादृशं चेदपि नित्यपृथिवी चेदपि अथवा अनित्यपृथिवी चेदपि रूपरसगन्धस्पर्शाः ये सन्ति ते अनित्याः एव। रूपं वा स्यात्, रसः वा स्यात्, गन्धः वा स्यात्, स्पर्शः वा स्यात्, एतत् सर्वमपि अनित्यं, नाम उत्पद्यते विनश्यति च। पाकजाश्च पाकेन उत्पद्यन्ते। के उत्पद्यन्ते? रूपम् अथवा रसः, गन्धः, स्पर्शः सर्वम्। पाकः नाम कः? तेजस्संयोगः। पाकः इत्यस्य तेजस्संयोगः। वयमपि प्रतिदिनं व्यवहारं पाकं कुर्मः इति। पाकः इत्यस्य अर्थः कः? तेजस्संयोगः। तेजसः यदा संयोगः भवति तस्य पाकः इति नाम। तेन पाकस्य कारणात् पृथिव्याः पूर्वरूपादयः नश्यन्ति, अन्ये जायन्ते इति पाकजाः। यदि वयम् आम्रफलस्य उदाहरणं स्वीकुर्मः, आम्रफलं यदा जातं तदा तत्र पीतरूपम् आगतम्। आम्रफलावस्थात् पूर्वं किं रूपम् आसीत्? तत्र आम्रस्य हरितरूपम् आसीत्। हरितरूपं पीतं कथं जातं? तत्र पाकः जातः अस्ति, तेजस्संयोगः जातः अस्ति। तेजसः संयोगेन पूर्वरूपादयः नश्यन्ति। पूर्वं यद् रूपम् आसीत् हरितरूपं तद् नश्यति, अन्ये जन्यन्ते, पीतरूपम् उत्पद्यते इति। तत्र किं कारणं? पाकः एव तत्र कारणम् इति पाकजाः। एते रूपरसगन्धस्पर्शाः। रूपमपि जातं, रसः अपि जातः। पूर्वम् आम्लरसः आसीत् आम्रे, इदानीं मधुररसः आगतः, गन्धः अपि आगतः, स्पर्शः अपि आगतः।
पूर्वं दार्ढ्यमासीत् इदानीं मृदु जातम् इति एतत् सर्वमपि पाकस्यैव तत्र कारणत्वम् इति नैयायिकाः दृढं वदन्ति। आपः जलस्य विषये इदानीं वदति। अप्त्वसामान्ययुक्ताः आपः जलत्वजातियुक्ताः ये सन्ति ते ताः आपः। तत्र नित्यबहुवचनम् आपः इति। रसनेन्द्रिय शरीर सरित् समुद्र हिमकरकादिरूपाः। आपः कीदृशाः सन्ति? रसनेन्द्रिय शरीर सरित् समुद्र हिमकरकादिरूपाः। रसनेन्द्रियं शरीरं सरित् समुद्र हिम करकादिरूपाः। कीदृशमस्ति जलस्य रूपम् इत्युक्ते जलस्य वैशिष्ट्यं किम् इत्युक्ते कुत्र कुत्र अस्ति जलं कुत्र कुत्र भवति तद्वदति सः। रसनेन्द्रिये जलं भवति, वयं जानीमः, जिह्वायां जलस्य अनुभवः अस्ति, शरीरे जलमस्ति, विज्ञानमपि एतदेव भवति, शरीरे बहुभागः एतावान् भागः जलमस्ति, जलीयभागः इति विज्ञानमपि अङ्गीकरोति। सरित् नद्यां जलमस्ति, समुद्रे जलमस्ति, हिमः अपि जलमेव, जलस्य रूपमेव। करक इत्यस्य लघुशिलाखण्डः इत्यर्थः। यदा महती वृष्टिः आगच्छति कुत्रचित् दृढशिलाखण्डाः पतन्ति, ते शिलाखण्डाः कस्य कीदृशाः? ते जलसम्बद्धाः एव, जलीयाः एव ते शिलाखण्डाः। एतत् सर्वं जलमेव इति तत्र उच्यते। एतत् सर्वं जलमेव, आपः एव। गुणाः के सन्ति तर्हि? जले के गुणाः सन्ति? गन्धः, गन्धवर्ज, गन्धं विहाय पूर्वोक्त गुणवत्याः। पूर्वं ये गुणाः उक्ताः, तत्र पूर्वं पृथिव्याः गुणाः उक्ताः। रूपरसगन्धस्पर्श संज्ञा संयोग विभाग परत्व अपरत्व द्रवत्व संस्कार इति उक्तम्। अत्र जलविषये गन्धवर्जाः, गन्धं विहाय गन्धवर्जाः, स्नेहयुक्तपूर्वोक्तगुणम्। गन्धं विहाय अन्ये सर्वे गुणाः सन्ति, स्नेहः अपि अस्ति। स्नेहः इति जलस्य कश्चन विशेषः गुणः। यदा वयं पिष्टं योजयामः, गोधूमपिष्टम् अथवा अन्यत् पिष्टं यदा योजयामः, जलं यदा तत्र योजयामः, तदा तत् पिष्टं तस्य पिण्डं जायते, पिष्टं मिलित्वा एकमेव भवति। तस्य तत्र किं कारणम् इत्युक्ते स्नेहः कारणम्। यत् तैलसम्बद्ध कश्चन गुणविशेषः यः अस्ति तस्यैव स्नेहः इति नाम। तस्मात् कारणात् एव पिण्डं वयं कर्तुं शक्नुमः, एकत्र समग्रं योजयितुं शक्नुमः, एकं समूहं निर्मातुं शक्नुमः। तस्य कारणीभूतः कः अस्ति? स्नेहः इति तस्य कारणमस्ति। पूर्वोक्तगुणवत्याः। गन्धवर्ज, गन्धः नास्ति किन्तु अवशिष्टाः सर्वे गुणाः सन्ति, स्नेहोऽपि अस्ति। पूर्वोक्तगुणवत्याः। अत्रापि तथैव नित्याः अनित्याश्च। नित्याः के? नित्याः परमाणुरूपाः। नित्यानां रूपादयः नित्याः, रूपमपि तत्र नित्यमेव। परमाणूनां रूपमपि नाम जलीयं रूपमपि नित्यमेव। अनित्यानाम् अनित्याः, अनित्याः ते अनित्यमेव, तत्सर्वं स्पष्टमेव अस्ति। इदानीं तेजसः निरूपणं करोति। अत्र किञ्चन वैशिष्ट्यम् अस्माभिः द्रष्टुं शक्यते। तेजस्सामान्यवत् तेजः। तेजः तेजस्त्वसामान्यं, तेजस्त्वं यस्मिन् अस्ति तादृशं तेजस्त्वजातिः यत्र अस्ति तदेव तेजः। तेजः बहुविधम् इति अस्माभिः अत्र स्पष्टं ज्ञातुं शक्यते। एतत् सामान्यतः वयम् एतादृशं चिन्तनं न कुर्मः। अत्र ते स्पष्टं वदन्ति। चक्षुः शरीर सवितृ सुवर्ण वह्नि विद्युदादि प्रभेद। तेजसः बहवः प्रभेदाः सन्ति। चक्षुरिन्द्रियं तैजसम् इति नैयायिकाः वदन्ति। शरीरे तु तेजः अस्ति, वयं जानीमः। सवितृ सूर्यः अस्ति। सुवर्णमपि तैजसम् इति नैयायिकाः वदन्ति। सुवर्णमपि प्रसिद्धं सुवर्णमस्ति तत् तैजसम् इति वदन्ति। वह्नि अग्निः तु प्रसिद्धः एव। सामान्यतः अग्निमेव वयं तेजः इति व्यवहरामः, किन्तु केवलम् अग्निः तेजः न।
चक्षुः अपि तेजः एव, शरीरमपि तेजः एव, सूर्यः अपि तेजस्वरूपः, सुवर्णमपि तेजसं, विद्युदादि विद्युत् यदा वृष्टिकालः वृष्टिः यदा भवति यदाकाशे वयं द्रष्टुं शक्नुमः तस्य नाम विद्युत् इति घटित् इति वदामः। तदपि तेजः एव, सोऽपि तेजः एव। के गुणाः सन्ति यत्र रूपं, स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, द्रवत्वं, संस्कारः, एते सर्वेपि गुणाः तेजसि सन्ति। नित्यमनित्यं च पूर्ववत्, नित्यं परमाणुरूपम्, अनित्यं कार्यरूपम्, तदपि पुनः चतुर्विधम्। उद्भूतरूपस्पर्शम्, अनुद्भूतरूपस्पर्शम्, अनुद्भूतरूप उद्भूतस्पर्शम्, उद्भूतरूप अनुद्भूतस्पर्शम् इति चतुर्विधम्। तेजसः चातुर्विध्यम् तत्र कथयति। किं किम् उदाहरणं, यदा उदाहरणं वदति तदा स्पष्टं भवति। उद्भूतरूपस्पर्शं यथा सौरादितेजः पिण्डीभूतम् अन्यादिकं च। उद्भूतरूपस्पर्शम्, उद्भूतरूपं स्पष्टमेव तस्य रूपं नाम वर्णादिकं दृश्यते, रूपस्पर्शं च, स्पर्शः अपि अनुभूयते। कस्य स्पर्शः, कीदृशः स्पर्शः तेजसः इत्युक्ते एते सर्वे तेजसः प्रभेदाः। तेजसः चातुर्विध्यम्, उद्भूतरूपस्पर्शम्, अनुद्भूतरूपस्पर्शम्, अनुद्भूतरूप उद्भूतस्पर्शम्, उद्भूतरूप अनुद्भूतस्पर्शम्। उदाहरणं किं, सौरादितेजः, सूर्यस्य यत् तेजः अस्ति तद् उद्भूतरूपस्पर्शम्, सूर्यं वयं द्रष्टुमपि शक्नुमः, उद्भूतरूपम् अस्ति सूर्यस्य, स्पर्शः अपि, उष्णम् इत्यपि अस्माकम् अनुभवः अस्ति, पिण्डीभूतम् अन्यादिकं च। अग्निः अपि तथैव, अग्निः स्पर्शपरतः स्पष्टं दृश्यते, अग्नेः अनुभवः अपि अस्माभिः प्राप्तुं शक्यते, उष्णादि अनुभवः। तदेव सः वदति उद्भूतरूपस्पर्शं च। अग्रिमं सः वदति सुवर्णं तु उद्भूत अभिभूतरूपस्पर्शः। तत्र सुवर्णस्य रूपं वा स्पर्शः वा अस्माभिः अनुभोक्तुं न शक्यते, किन्तु तथापि सुवर्णं तैजसमेव। सुवर्णं तु उद्भूत अभिभूतरूपस्पर्शं न अनुद्भूतरूपस्पर्शम्। सुवर्णं यदस्ति तद् अनुद्भूतरूपस्पर्शम्। तत्र सुवर्णे रूपमस्ति, स्पर्शोऽप्यस्ति, किन्तु अनुद्भूतः। किमर्थमिति तत्र वदन्ति, सुवर्णं तु उद्भूत अभिभूतरूपस्पर्शं न अनुद्भूतरूपस्पर्शम्। अनुद्भूतरूपत्वे अचाक्षुषं स्यात्। यदि तस्मिन् सुवर्णे अनुद्भूतरूपम् अस्ति इति वदामः, अचाक्षुषं स्यात्, तर्हि द्रष्टुमेव न शक्येत। रूपं यदि अनुद्भूतमस्ति न दृश्यते, अचाक्षुषं स्यात्, न दृश्यते इति वक्तव्यं स्यात्। अनुद्भूतस्पर्शत्वे त्वचा न गृह्येत, स्पर्शः अपि अनुद्भूतः इति यदि वयं वदामः, त्वचा अपि न गृह्येत, त्वगिन्द्रियेणापि न गृह्येत, किन्तु सुवर्णं वयं स्प्रष्टुं शक्नुमः। अतः वदति सः अभिभवस्तु, तस्य अभिभवः अस्ति, तस्मादुपरि कः अस्ति इत्युक्ते बलवत् सजातीयेन पार्थिवरूपेण स्पर्शेण च। सुवर्णं यदस्ति, सुवर्णं वस्तुतः मूलं सुवर्णं, तस्य रूपं नास्ति। तत्र कथं तत्र रूपम् आगतम् इत्युक्ते अभिभवः कथं कृतः, सजातीयः पार्थिवरूपं यदस्ति, पृथिव्याः यद् रूपमस्ति तदेव तत्र दृश्यते। स्पर्शोऽपि तथैव, पृथिव्याः यः स्पर्शः दृढम् इत्यादिकं ज्ञायते तत् तत्र अस्ति। अतः अनुद्भूतरसस्पर्शं यदस्ति तत् सुवर्णं, सुवर्णस्य विषये वक्तुं शक्यते। अनुद्भूतरूपस्पर्शं तेजः, यथा चक्षुरिन्द्रियम्। अनुद्भूतरूपस्पर्शः कीदृशः, तेजः। कीदृशं तेजः, चक्षुरिन्द्रियम्। चक्षुरिन्द्रियम् अनुद्भूतरूपं, चक्षुरिन्द्रियं वयं द्रष्टुं न शक्नुमः, स्पर्शोऽपि अस्माभिः द्रष्टुं न शक्यते, अनुभोक्तुं न शक्यते, किन्तु सः अपि तेजः एव, चक्षुरिन्द्रियमपि तेजः एव। अनुद्भूतरूप उद्भूतस्पर्शं कीदृशम्, अनुद्भूतरूपम् उद्भूतस्पर्शम्। एतत् उदाहरणं सः वदति, तप्तवारिस्थं तेजः। उष्णजले यत् तेजः अस्ति तत् तेजः
तेजसः अनुद्भूतरूपम् यद्यपि तत्र तेजः अस्ति किन्तु न दृश्यते अनुद्भूतरूपम् तेजसः दर्शनं नास्ति किन्तु उद्भूतस्पर्शम् यदि वयं स्पृशामः उष्णम् इति अस्माकं भानं भवति अतः अनुद्भूतरूपम् उद्भूतस्पर्शं कीदृशं तप्तवारिस्थं तेजः उद्भूतरूप अनुद्भूतस्पर्शं यदन्तिममत्र उक्तम् उद्भूतरूप अनुद्भूतस्पर्शं कीदृशं प्रदीपप्रभामण्डलम् यदा वयं दीपं ज्वालयामः दीपं परितः काचित् प्रभा भवति प्रदीपप्रभामण्डलं तत् प्रभामण्डलं कीदृशम् उद्भूतरूप अनुद्भूतस्पर्श तत्र तस्य रूपम् अस्माभिः ज्ञायते उद्भूतरूपम् अस्ति अनुद्भूतस्पर्शः तत् स्पर्शः अस्माभिः तथा अनुभोक्तुं न शक्यते प्रभामण्डलस्य स्पर्शः दीपं वयं प्रष्टुं शक्नुमः तत्र उष्णमित्यपि ज्ञानं भवति किन्तु समीपे यद् मण्डलं भवति प्रभामण्डलं तस्य स्पर्शं वयं प्राप्तुं न शक्नुमः इत्येवं तेजसः चातुर्विध्यम् उद्भूतरूपस्पर्शम् अनुद्भूतरूपस्पर्शम् अनुद्भूतरूप उद्भूतस्पर्शम् उद्भूतरूप अनुद्भूतस्पर्शम् इति चातुर्विध्यं तेजसा अस्ति समयः अतीतः इत्यतः कक्षाम् अत्रैव समापयामः मङ्गलश्लोकेन तदनन्तरं वायुनिरूपणम् अग्रे क्रियते वायुत्वादि अभिसम्बन्धत्वान् वायुः इति मङ्गलश्लोकं वदामः बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेष सर्वेभ्यः धन्यवादाः शुभदिनम्